ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः। त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपि नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री प्रदोषपूजा दर्शन फलवर्णनम्। सायंकाले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूत्तव। तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः। तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव। अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम्। शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह। प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः ततसत्यमभवत् खलु
सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते। एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न च शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा। दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा। नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं। तस्मादुत्पादिताः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारणं तावन् न कृतं श्रुतिचोदितं। रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे। दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवैः सह संलापो न त्वया कृत एव हि। पुण्याः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः। एतादृशेन दुष्टेन प्रदोषे देवयो गतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता। शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत्। शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः। जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं। तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं। शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः
त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणां ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री प्रदोषपूजा दर्शन फलवर्णनं सायंकाले त्वया दृष्टं शिवलिंगं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूत्तव तदिदं पुण्यमुत्कृष्टं तत्प्रभावात्तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न च शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्न भक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादिताः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारणं तावन् न कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वालिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवैः सह संलापो न त्वया कृत एव हि पुण्याः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे देवयो गतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं
गुरुशङ्करपूजनम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं ये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री प्रदोषपूजा दर्शन फलवर्णनं सायंकाले त्वया दृष्टं शिवलिंगं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूत्तव तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम्। शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः ततः सत्यमभवत् खलु
सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते। एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न च शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा। दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा। नीचान्न भक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं। तस्मादुत्पादिताः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारणं तावन् न कृतं श्रुतिचोदितं। रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वालिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे। दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवैः सह संलापो न त्वया कृत एव हि। पुण्याः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः। एतादृशेन दुष्टेन प्रदोषेदेव योगतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता। शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत्। शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः। जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं। तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं। शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनं। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः
त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री प्रदोषपूजा दर्शन फलवर्णनं सायंकाले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूत्तव तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव अन्यथा तादृशं पुण्यं देवानामपि दुर्लभं शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न च शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा नीचान्न भक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं तस्मादुत्पादिताः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारणं तावन् न कृतं श्रुतिचोदितं रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वालिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवैः सह संलापो न त्वया कृत एव हि पुण्याः शिवकथालापाः सर्वथा न श्रुतास्त्वया
रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः एतादृशेन दुष्टेन प्रदोषे देवयो गतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता शिवलिङ्गं न दृष्टं चेत् सायङ्काले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत् शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनम् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये
नमस्तेस्तु लम्बोदरायेकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ श्री प्रदोषपूजा दर्शन फलवर्णनम्। सायंकाले त्वया दृष्टं शिवलिङ्गं समर्चितं तेन पुण्यप्रभावेन ज्ञानमेवमभूत्तव। तदिदं पुण्यमुत्कृष्टं तत्प्रभावात् तवेदृशी मतिर्युक्ता न सन्देहः। तत्पुण्यं तादृशं यतः शङ्करानुग्रहेणेव तत्पुण्यमभवत्तव। अन्यथा तादृशं पुण्यं देवानामपि दुर्लभम्। शिवलिङ्गार्चनं दृष्ट्वा सायंकाले विशेषतः स्वयं नृत्यति सन्तुष्टो दिव्यदेवगणैः सह। प्रदोषसमये दृष्टं शिवलिङ्गं समर्चितं सर्वकामदमित्याहुः तत्सत्यमभवत् खलु। सन्दिहानः शिवाचारे पापिष्ठो न प्रवर्तते। एतादृशं महाभाग्यं मधुना दृष्टमद्भुतं तव स्वरूपं विज्ञातं त्वयापि न च शिवार्चनं कृतं पापेन नीतानि दिनानि खलु सर्वदा। दुष्प्रतिग्रहलोलस्त्वं दुराचाररतः सदा न स्नानकर्मनिरतो वैदिकं ज्ञायतेऽपि वा। नीचान्नभक्षणेनैव वयोनीतं त्वया खलु मद्यपाङ्गनया साकं बहुकालमवस्थितं। तस्मादुत्पादिताः पुत्राः कन्यकाश्च दुरात्मना त्रिपुण्डधारणं तावन् न कृतं श्रुतिचोदितं। रुद्राक्षाणां च धरणं कदाचिन्न कृतं त्वया बिल्वपत्रं न निक्षिप्तं जलं वा लिङ्गमस्तके न दीपवर्तिका दत्ता त्वया शङ्करमन्दिरे। दीपप्रदानवार्ता तु दूरतस्तव सर्वथा न सोमवासरे भुक्तं नियमान्निशिसादरं शाम्भवैः सह संलापो न त्वया कृत एव हि। पुण्याः शिवकथालापाः सर्वथा न श्रुतास्त्वया रुद्राध्यायो न जप्तो हि मन्त्ररत्नसमाश्रयः। एतादृशेन दुष्टेन प्रदोषे देवयो गतः शिवलिङ्गं त्वया दृष्टं कृतकृत्योऽसि तावता। शिवलिङ्गं न दृष्टं चेत् सायंकाले त्वया तदा आकल्पं नरकात् घोरात् प्रच्यवस्ते कथं भवेत्। शिवाचारविहीनानां नरकात् निर्गमा कथं पुत्रादिभिः सहावासो नरकेष्वेव कोटिशः। जन्मोत्तरं वा सततं शिवमर्चय सादरं जातिस्मरत्वं सम्प्राप्य तेन पुण्येन सत्वरं। तत्त्वज्ञानस्य धर्माणां यागानामपि यत् फलं तत्फलं केवलं मन्ये श्रीमहादेवपूजनं। शिवार्चनेन सर्वेषां कामानां सिद्धिरित्यतः प्रयत्नैर्बहुभिर्नित्यं कुरु शङ्करपूजनम्।